యాదాద్రి శ్రీ లక్ష్మీ నరసింహస్వామిని దర్శించుకున్నారు. ఖైరతాబాద్ ఎమ్మెల్యే దానం నాగేందర్ ఆలయ కార్యనిర్వహణాధికారి భాస్కర్రావు ఆధ్వర్యంలో దర్శన ఏర్పాట్లు చేశారు. అనంతరం వేద ఆశీర్వదనం అందించి ప్రసాదం అందజేశారు. पश्यति पौत्रं प्रजया पशुभिर्मित्रनैर्जायते यस्यैवमवर्धयति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यशस्वी यशसे मम गजेन्द्रावतीमुपजते मयावः एवमोऽन्धा परमेष्ठे सुवर्चात् समानानां तमश्लोको अस्तु पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मित्रनैर्जायते यस्यैवमवर्धयति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यशस्वी यशसे मम गजेन्द्रावतीमुपजते मयावः एवमोऽन्धा परमेष्ठे सुवर्चात् समानानां तमश्लोको अस्तु पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मित्रनैर्जायते यस्यैवमवर्धयति शतमेनमेव शतात्